పరమాత్మనే యుపురాధీశం విష్ణు నారాయణం హరిం వాసుదేవం జగన్నాథం కృష్ణం వందే జగద్గురు ఓం శ్రీ గురుభ్యో శ్రీగరుభ్యో నమీ ఓ శ్రీమన్నారాయణీయము ప్రథమస్కందరిచ్ఛేదము ఒకటవ దశకము భగవన్మహిమా सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यम् जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयदन्यत् तन्वा वाचा धिया वा भजति जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेन गुरुपवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुश श्रूयते व्यासवाक्यं तत् परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधिपरमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यम् खलु वि मलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वम् सकल इति वचस्त्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसेयप्रियामीक्षणाख्याम् तेनैवो प्रकृति प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरलितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टा ते सृष्टिचेष्टा बहुतरभवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं तद्वपुश्चिद्रसार्ध्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरसुधाम्भोधिफूरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रम् वितरति परमानन्दसान्द्राम् च इत्थम् निःशेषलभ्यो निरवधिकपलः पारिजातो हरे त्वम् क्षुद्रन्तम् शक्रवाटी ध्रुमभिलषति व्यर्थमर्थिप्रजोयम् कारुण्यात् काममन्यम् ददति खलु परे स्वात्मदस्त्वम् विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् वैयुच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वं चात्मा राम एवेत्य तुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजः वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् सङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि श्रीहरये नमः